अथ महाकाशस्थलम् पिण्डाण्डस्थं यथाकाशम् पिण्डाण्डस्थं यथाकाशम् न भिन्नम् तद्वदात्मनः न भिन्नम् तदात्मनः अभिन्नः परमात्मेति अभिन्नः परमात्मेति महाकाशस्थलं विदुः महाकाशस्थलं विदुः यथा न भिन्नमाकाशम् यथा न भिन्नमाकाशम् घटेषु च मठेषु च घटेषु च मठेषु च तथाण्डेषु च पिण्डेषु तथाण्डेषु च पिण्डेषु स्थितो ह्यात्मान भिद्यतः स्थितो ह्यात्मान भिद्यतः अनिर्देश्यमनौपम्यम् निर्देश्यमनौपम्यम् अवाङ्मनसगोचरम् अवाङ्मनसगोचरम् सर्वतोमुख सम्पन्नम् सर्वतोमुख सम्पन्नम् सत्तानन्दम् चिदात्मकम् सत्तानन्दम् चिदात्मकम् कालातीतं कलातीतं कालातीतं कलातीतं क्रमयोगादिवर्जितं क्रमयोगादिवर्जितम् स्वानुभूतिप्रमाणस्थम् स्वानुभूतिप्रमाणस्थम् ज्योतिषामुदयस्थलम् ज्योतिषामुदयस्थलम् शिवाख्यं परमं ब्रह्मा शिवाख्यम् परमम् ब्रह्म परमाकाशलक्षणम् परमाकाशलक्षणम् लिङ्गमित्युच्यते सद्भिः लिङ्गमित्युच्यते सद्भिः यद्विना न जगत् स्थितिः यद्विना न जगत् स्थितिः परमाकाशमव्यक्तम् परमाकाशमव्यक्तम् प्रबोधानन्दलक्षण लिङ्गम् ज्योतिर्मयम् प्राहुः लिङ्गम् ज्योतिर्मयं प्राहुः लीयन्ते प्राहु यत्र योगिनः लीयन्ते यत्र योगिनः संविदेव पराकाष्ठा संविदेव पराकाष्ठा परमानन्दरूपिणी परमानन्दरूपिणी तामाः परमाकाशम् तामाः परमाकाशम् मुनयो मुक्तसंशयाः मुनयो मुक्तसंशयाः संशयाः तरङ्गादि यथा सिन्धाः तरङ्गादि यथा स्वरूपानातिरिच्यते तथा शिवाचिदाकाशाद् तथा शिवाचिदाकाशाद् विश्वमे तन्न भिद्यते विश्वमे तन्न भिद्यते यथा पुष्पफलाशादि यथा पुष्पफलाशादि वृक्षरूपान्न भिद्यते वृक्षरूपान्न भिद्यते तथा शिवात् पराकाशात् तथा शिवात् पराकाशात् जगतो नास्ति भिन्नता जग तो नास्ति भिन्नता यथा ज्योतिं शिभासन्ते यथा ज्योतिं शिभासन्ते भूताकाशे पृथत् पृथक् भूताकाशे पृथक् पृथक् तथा भान्ति पराकाशे तथा भान्ति पराकाशे ब्रह्माण्डानि विशेषतः ब्रह्माण्डानि विशेषतः निरस्तोपाधिसम्बन्धम् निरस्तोपाधि सम्बन्धम् निर्मलम् संविदात्मकम् निर्मलम् संविदात्मकम् पराकाशम् जगचित्र पराकाशम् जगचित्र विलासालम्ब भतिकम् इति महाकाशस्थलम्